पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे दुर्वादिध्वान्तरवे वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदयालवे। श्रीराघवेन्द्राष्टाक्षरस्तोत्रं जगन्नाथदासारविरचित गुरुराजाष्टाक्षरं स्यात् महापातकनाशनम् एकैकमक्षरं चात्र सर्वकाम्यार्थसिद्धिदं रकारोच्चारणमात्रेण रोगहानिर्न संशयः घकारेण बलं पुष्टिः आयुः तेजस्य वर्धते वकारेणात्र लभते वाञ्छितार्थं न संशयः द्रकारेण अघराशिस्तो द्राव्यते धृतमेव हि यकारेण यमाद्बाधो वार्यते नात्र संशयः नकारेण नरेन्द्राणां पदमाप्नोति मानवः मकारेणैव माहेन्द्रम् ऐश्वर्यं याति मानवः गुरोर्नाम्नाश्च महात्म्यम् अपूर्वं परमाद्भुतम् तन्नाम स्मरणादेव सर्वाभीष्टं प्रसिद्ध्यति तस्मात् नित्यं पठेद्भक्त्या गुरुपादरतः सदा। श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः सर्वान् कामान् वाप्नोति नात्र कार्याविचारणाम् अष्टोत्तरशतावृत्तिं स्तोत्रस्यास्य करोति यः तस्य सर्वार्थसिद्धिः स्यात् गुरुराजप्रसादतः। एतदष्टाक्षरस्यात्र माहात्म्यं वेत्ति कः पुमान् पठनादेव सर्वार्थसिद्धिर्भवति नान्यथा। स्वामिना राघवेन्द्राख्या गुरुपादाब्जसेविना कृतमष्टाक्षरस्तोत्रं गुरुप्रीतिकरं शुभम् इति श्रीगुरुराजगन्नाथाचार्यविरचित श्रीराघवेन्द्राष्टाक्षरस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। नाहं कर्ता हरिः कर्ता।